ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु चातुरर्थिकप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे गतः पाठः सप्तमः पाठः प्रवृत्तः। अस्मिन् पाठे वयं सर्वादौ तत्र वार्तिकं पठितवन्तः। खलतिकादिषु वचनम् इति, नाम खलतिकादिगणपठितेभ्यः शब्देभ्यः तत्र प्रत्ययस्य लुपि सति तत्र प्रकृतेः यद्वचनं भवति तद्वचनमेव अतिदिश्यते, लिङ्गं तु नातिदिश्यते। अतः खलतिकस्य पर्वतस्य अदूरभवानि खलतिकं वनानि इति उदाहरणं तत्र साधितम् अस्माभिः। खलतिकमिति तत्र नाम एकवचने एव भवति, यतः विग्रहे खलतिकस्य इति श्रूयते। खलतिकः इति पुल्लिङ्गस्थः, तद्वत् पुल्लिङ्गत्वं तु तस्य न भवति, वनानि इत्यस्य एव लिङ्गं तत् गृह्णाति इति कृत्वा ततः परं मनुष्यरूपी प्रतिषेधः इति वार्तिकम् अस्माभिः पठितम्। तत्र च तस्य अर्थः अस्माभिः ज्ञातः यत् मनुष्यात्मके लुप्तप्रत्ययार्थे यानि विशेषणानि तेषां प्रकृतिलिङ्गवचनप्रतिषेधः भवति इति। यथा चञ्चा अभिरूपः इति, एवं किल। तर्हि प्रकृते चञ्चा इति प्रकृतिः स्त्रीलिङ्गे आसीत्, नैव, प्रकृतिवत् लिङ्गवचनप्रतिषेधः इति उच्यते तत्र। तर्हि तत्र चञ्चा अभिरूपः, अत्र अभिरूपः इति पदानुरूपम् एतस्य पदस्य यथा अस्माकं लिङ्गं वर्तते तल्लिङ्गं चञ्चा इत्यस्य न भवति इति। कुतः? प्रतिषेधत्वात् इति। अतः चञ्चा इत्यस्य लिङ्गं तल्लिङ्गम् अभिरूपः इत्यस्य न भवति इति। यद्यपि तत्र मनुष्यलुपि प्रतिषेधः इत्युक्तमस्ति, तत्र चञ्चा इव मनुष्यः इति विग्रहे तत्र कन् प्रत्ययः विधीयते संज्ञायां, ततः लुम् मनुष्य इत्यनेन तस्य लुक् भवति। ततश्च तत्र चञ्चाशब्दः अत्र मनुष्यवाचकः खलु। अतः तत्र तेन अभिरूपः इति तस्य विशेष्यं यदस्ति तस्य लिङ्गं न गृहीतं प्रकृते उक्तप्रतिषेधवशात्, नाम विशेषणानां च जातेः तस्य अयं प्रतिषेधः अस्माभिः गतपाठे पठितः। ततः परं वर्णादिभ्यश्च इति सूत्रं पठितं। तत्र उक्तं यत् अजनपदार्थः अयम् आरम्भः भवति, अतः वर्णानाम् अदूरभवं नगरं वर्णाः इति भवति इति। नाम वर्णादिभ्यश्च इत्यस्य चातुरर्थिकप्रत्ययस्य लुप् भवति, न वर्णादिभ्यः परस्य यः विहितः चातुरर्थिकप्रत्ययः तस्य लुप् भवति इति। अजनपदार्थः अयम् आरम्भः इत्यपि अस्माभिः विशेषः तत्र दृष्टः। अतः एव उदाहरणे वर्णानाम् अदूरभवं नगरम् इत्युक्तं, वर्णानाम् अदूरभवः जनपदः इति नोक्तम्। ततश्च सूत्रम् अस्माभिः पठितं शर्करा यावा इति। तस्य अर्थः अस्मात् चातुरर्थिकस्य वा लुप् स्यात् इति अर्थः पठितः। तत्र शर्कराशब्दात् औत्सर्गिकः अण् भवति,
अपि च ठक् छौ च इति अग्रिमं यत् सूत्रं पठितं तेन ठक् ठक् प्रत्ययोऽपि भवति छप् प्रत्ययोऽपि भवति। किञ्च विञ्छणकठ इति सूत्रे कुमुदादिगणे अस्य पाठः वर्तते, अतः ठच् अपि भवति। वराहादिगणे अपि अयं वर्तते, अतः कक् अपि भवति। एवञ्च आहत्य प्रत्यये लुप् पक्षे, अणपक्षे, ठक् पक्षे, छप् पक्षे, ठच् पक्षे, कक् पक्षे च क्रमशः षड्रूपाणि भवन्ति। शर्करा, शार्करं, शार्करिकं, शार्करीयं, शार्करिकं, शार्करकं। तत्र अन्तिमे रूपे अधुनापि अस्माकं तत्र जिज्ञासा वर्तते एव। अग्रे कश्चन किमपि तादृशं रूपं यदि आगमिष्यति तर्हि तत्रैव द्रक्ष्यामः, अथवा किमपि समाधानं यदि लप्स्यते वयं निश्चयेन चर्चां कुर्मः। सद्यः शर्करा क इत्यवस्थायां भसंज्ञायाम् अप्राप्तायां तत्र कथं वा शर्करा इत्यस्य अकारस्य लोपः स्यात्। अत्र मया यथामति विचारः यद्यपि कृतः, तत्र पुंवद्भावप्रकरणस्थः विचारः अपि अत्र कृतः, कदाचित् पुंवद्भावः भवितुमर्हति वा इति, परन्तु तादृशी अपि स्थितिः मया तु न बुद्धा। अथवा ह्रस्वविधानं कदाचित् स्यात् वा इत्यपि तत्र मया प्रयत्नः कृतः। घरोपकल्पचेरड् इत्यादीनि सूत्राणि यानि पूर्वं पठितानि तैः अपि अत्र यत्नः कृतः, परन्तु सद्यः मम न स्फुरितं। यदि भवन्तः तत्र सुधीयः श्रोतारः अत्र शर्करा क इत्यवस्थायाम् अस्य आ इत्यस्य लोपो वा ह्रस्वो वा कथं विधेयः इति यदि भवतां स्फुरितं स्यात् तर्हि भवन्तः अवश्यं मामपि बोधयन्ति। अपि च प्रकृते विद्वद्भिः सह चर्चां कृत्वा यदि एषः पाठः न युज्यते इति स्यात् तर्हि तत्र अवश्यम् अहं पश्चात् काले कथयिष्यामि, अथवा अग्रे कदाचित् तद्धितेषु एव अस्य समाधानं लभ्येत, तदपि अस्माभिः बुद्धौ स्थापनीयम्। सद्यः अयं विचारः चिन्तनकोटौ अथवा संशयकोटौ अस्माभिः स्थाप्यते। कदाचित् प्रकरणान्तरे अस्य समाधानं लभ्येत, अथवा समाधानं स्यादेव पूर्वं, परन्तु सद्यः न स्फुरति सः तत्समाधानम्, अतः द्रष्टव्यं। तत्र टीकाकर्तृभिरपि अन्यैरपि टीकाकर्तृभिः तत्र यत्किमपि वचनमेव न उक्तम् इति कृत्वा तत्र अयं विचारः संशयकोटौ एव सद्यः अस्माभिः स्थाप्यते। भवतु, समाधानं यदि स्यात् तर्हि अवश्यं तत्र वक्ष्यते। भवतु नाम। ततः अग्रे एतावान् विषयः गतपाठे पठितः। एवञ्च अयं सप्तमः पाठः सम्पन्नः। इदानीं चातुरर्थिकप्रकरणस्य, तद्धितेषु चातुरर्थिकप्रकरणस्य अष्टमः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र वयम् अग्रिमं सूत्रं पठामः। तत्र अग्रिमं सूत्रं भवति एवम्। आम्, नद्यां मतुपु इति। तत्र नदी इति शब्दस्य ईकारान्तस्य सप्तमी विभक्तेः एकवचनं भवति नद्याम् इति वयं जानीमः। ततः द्वितीयं पदं भवति मतुपु इति। तत्र तद्धिताः ज्ञाप्रातिपदिकाः प्रत्ययः परश्च एतत् सर्वमपि अनुवर्तते। सूत्रस्य अर्थः कर्तव्यः, व्याख्याता किं कथयति तत् पश्यामः। कथयति चातुरर्थिक इति। मूले उक्तं चातुरर्थिकः नाम नद्यां मतुप् प्रत्ययः भवति, स च प्रत्ययः चातुरर्थिकः नाम चतुरर्थी या अस्माभिः पठिता
सा यदि विवक्षिता भवति तदा इति अर्थः। सम्यक्। ततः शेषपूर्णं नाम शेषपूर्णेन सूत्रस्य व्याख्यानं कृतम्, अर्थः उक्तः ग्रन्थकारेण मूले इत्यर्थः। ततः उदाह्रियते किम्, इक्षुमती इति। तत्र इक्षु इति शब्दात् मतुप् प्रत्ययः केन, नद्यां मतुप् इत्यनेन। तत्र वस्तुतः ज्ञाप्रातिपदिकात् नद्याम् अभिधेयायां चातुरर्थिकः प्रत्ययः भवति। अर्थात् प्रकृतिप्रत्ययसंनियोगेन यदि नद्याः आख्या अथवा नद्याः अभिधेयत्वं यदि गम्यमानं भवति, कस्याश्चित् नद्याः संज्ञा यदि गम्यमानं भवति, नाम गम्यमानं भवति, अथवा नद्याः बोधः यदि जायमानः भवति, तदा तत्र मतुप् प्रत्ययः विधीयते इति। अतः तत्र इक्षुमती इति यद्रूपं साधनीयं, तर्हि तस्य विग्रहः कः कर्तव्यः इति चेत् तदेव नाम इक्षवः सन्ति अत्र इति विग्रहः कर्तव्यः। यत्र विशेषः अस्ति अग्रे वक्ष्यते, तदेव व्याख्याता अपि कथयन्नस्ति। न ततः पूर्वं किम् उक्तवान्, मतुपि उपावितौ इति। नाम यः मतुप् वर्तते तस्मिन् उकारः यः वर्तते, पकारः च यः वर्तते, तयोः उभयोः अपि इत् संज्ञा भवति इति। ततः तत्र विग्रहः उच्यते। नाम मतुपः किम् अवशिष्यते, मत् एतावदेव अवशिष्यते। ततः अग्रे विग्रहः उच्यते, व्याख्यात्रः इक्षवः सन्ति अस्मिन् इत्यर्थः। एवं किल। रूपं किं साधनीयम्, इक्षुमती इति साधनीयं। तर्हि इक्षवः सन्ति अस्मिन् वा अस्यां वा इति अपि तत्र विवेकः कर्तव्यः। अयं विग्रहः यः उक्तः, इक्षवः सन्ति अस्याम् इति वा, अथवा इक्षवः सन्ति अत्र, अथवा इक्षवः सन्ति अस्मिन् इति वा अर्थः। तत्र कः अर्थः कर्तव्यः इत्येतत् प्रकृते अस्तु अर्थविषये चिन्तयामः। प्रकृते इक्षुमत् इति शब्दः सिद्धः भवति। इक्षुशब्दात् मतुप् प्रत्यये तत्र उगितश्च, यतः मतुप् इति उगित अस्ति खलु, तत्र उपावितौ इत्युक्तं। नाम उकारस्यापि इति संज्ञा भवति, पकारस्यापि इति संज्ञा भवति। तर्हि तस्य उगिदन्तत्वात् तस्मात् उगितश्च इत्यनेन सूत्रेण ङिप् प्रत्ययः भवति। इक्षुमती सुप्रत्ययः हल्ङ्यादिना तस्य लोपः, इक्षुमती इति रूपं सिद्धं भवति। एवं खलु। तर्हि एषा तु काचित् नदी वर्तते, अतः विग्रहवेलायाम् इक्षवः सन्ति अस्याम् इति खलु वक्तव्यम्। एवं खलु। तत्र तदस्मिन् अस्ति इति देशे तन्नाम्नि इति सूत्रस्य सम्बन्धः वस्तुतः नास्ति अत्र। अपि च तत्र अन्यः कः अर्थः, तेन निर्वृत्तं न, तत् अदूरभवश्च तस्य निवासः। तर्हि तदस्मिन् अस्ति इति एतावदेव तत्र अर्थः अत्र कर्तव्यः इति भाति। तदस्मिन् अस्ति इति देशे, अथवा देशविशेषः अत्र नदी देशः ग्राह्यः। नाम नदी अपि एकः स्थानविशेषः एव खलु वर्तते। अतः वस्तुतः अत्र आरम्भसामर्थ्यात्, नद्यां मतुप् इति आरम्भसामर्थ्यादेव तत्र देशस्थाने नद्याः ग्रहणम् अत्र कर्तव्यम्। अतएव चातुरर्थिकः इति सूत्रार्थः सङ्गच्छते खलु। नाम कश्चन वा चातुरर्थिकः अत्र नाम तत्र चतुर्थ्यां विद्यमानः कश्चन वा अर्थः कल्पनीयः एव स्यात् किल, अन्यथा कथं
मतुप्रत्ययः भविष्यति। अतः देशः यः वर्तते सः नद्याख्यः देशः इति चिन्तनीयम् इति मया भाति। अतः एव इक्षवः सन्ति अस्मिन् इति यः विग्रहः कृतः, तत्र इक्षवः सन्ति अस्यां नद्याम् इति तत्र विग्रहः कर्तव्यः। सा नदी इक्षुमती नदी भवति इति वक्तव्यम् इति मे भाति। व्याख्यात्रा तु यदुक्तं यत् इक्षवः सन्ति अस्मिन् इति तत्तु चिन्तनीयम्। तत्र पाठभेदः अपि दृश्यते। अतः एव मम पुस्तकस्य सम्पादकः पादटिप्पण्यां लिखति तत्र इक्षूणां निवासः इत्यर्थः, तत्र तेन एतादृशः अपि अर्थः तत्र स्वीकृतः वर्तते। अस्तु, प्रसङ्गानुरोधेन तत्र यः युक्तः अर्थः सङ्गच्छते सः अर्थः ग्राह्यः। आहत्य प्रकृतिप्रत्यययोः मेलनेन नद्यर्थः तत्र गम्यमानः स्यात् इति तु अस्माभिः तत्र प्रयतनीयमेव। सम्यक्। ततः अग्रे अस्मिन् सूत्रे एतावानेव विशेषः। तत्र वृत्तिकारेण तावत् अन्यानि अपि उदाहरणानि दत्तानि, यतः उदुम्बरावती, मशकावती, वीरणावती, इमाः सर्वाः अपि नद्यः एव वर्तन्ते। तत्र सर्वत्रापि मतुप्रत्ययो वर्तते। सम्यक्। ततः अग्रे अग्रिमं सूत्रम् अधुना अस्माभिः आरभ्यते। मध्वादिभ्यश्च इति सूत्रे द्वे पदे स्तः। मध्वादिभ्यः इति एकं पदं, च इति पदान्तरं। सम्यक्। तत्र नद्यां मतुप् इत्यस्मात् मतुप् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि तत्र लभ्यते। समीचीनं भवतु। ततः तत्र मधु आदि येषां ते मध्वादयः एवं खलु विग्रहः बहुव्रीहिसमासः भवति। तर्हि पठनेनैव ज्ञायते, सूत्रस्य पदच्छेदेनैव ज्ञायते यदत्र कश्चन गणः विवक्षितः इति चेत् तर्हि मध्वादिगणः यः वर्तते तस्मिन् के शब्दाः पठिताः सन्ति इति अस्माभिः अवश्यम् एकवारं तत्र गणपाठः आवर्तनीयः। तत्र उच्यते, तत्र शब्दान् पठामि। मधु, बिस, स्थाणु, वेणु, कर्कन्धु, शमी, करीर, हिम, किशरा, शर्याण, मरुत्, वार्ताली, शर, इष्टका, आसुति, शक्ति, आसन्दी, शकल, शलाका, आमिषी, इक्षु, रोमन्, रुष्टि, रुष्य, तक्षशिला, कड, वट, वेट इति इमानि शब्दस्वरूपाणि अथवा एते शब्दाः दृश्यन्ते मध्वादिगणे। भवतु नाम किं कथयति व्याख्याता तदस्ति द्रष्टव्यम्। तत्र शेषपूर्णेन सूत्रं व्याचष्टे। मतुप् स्यात् चातुरर्थिक इति मूले पश्यन्तु। मतुप् स्यात् चातुरर्थिकः इत्येतावदेव उक्तवान्। तर्हि तत् सूत्रेण योजनीयं। सूत्रेण योजयित्वा सूत्रार्थः अवगन्तव्यः इत्यर्थः। तत्र उच्यते मध्वादिभ्यः मतुप्रत्ययः भवति, स च चातुरर्थिकः सः भवति इति। एवं किल इति सूत्रार्थः। तत्र उदाह्रियते किं मधुमान्। तत्र व्याख्याता कथयति मधूनां निवासः इत्यर्थः इति। तर्हि तत्र तदेव, अथवा मधूनि सन्ति अस्मिन् देशे।
मधूनि सन्ति अत्र इत्यपि विग्रहः कर्तुं शक्यते। मधूनां निवासः नाम तस्य निवासः इति चातुरर्थिकमादाय, युक्तियुक्तं चातुरर्थिकमादाय विग्रहः कर्तुं शक्यते। तर्हि मधुशब्दात् मतु प्रत्ययः, मधु मत्। देशः तत्र विशेषरूपः चेत् तर्हि तद् स्वादिकार्यं कृत्वा मधुमान् इति रूपं सिद्ध्यति। मधुमत् सुप्रत्ययः, एवं किल। तत्र पुनः दीर्घः नुमागमः, मधुमानत् सु हल्ङ्यादनसोर्लोपः संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः। एषा सर्वापि प्रक्रिया अस्माभिः शब्दाधिकारे पठिता वर्तते। मधुमान् इति रूपं सिद्धम्। समीचीनम्। अग्रे कथयति अनद्यर्थ आरम्भः इति। तदेव कथयति व्याख्याता। पूर्वेण सिद्धे किमर्थम् इदम् इत्यत आह। मधुप्रत्ययः एव खलु वक्तव्यः। नद्यां मधुवित्यनेन एव सिद्धिः भवितुम् अर्हति। तेनैव मधुप्रत्ययः अत्रापि उच्यताम् इति चेत् न। अयमारम्भस्तु अनद्यर्थः। गते सूत्रे तु नद्यां गम्यमानायामेव तत्र मतुः उच्यते गतसूत्रेण। प्रकृते तु नदीभिन्नस्य अर्थः यदि विवक्षितः तस्मिन् अर्थे मतुप्रत्ययो भवति इति अस्माभिः बुद्धौ स्थापनीयम्। समीचीनम्। ततः अस्मिन् सूत्रे अयमेव एतावानेव विशेषः अयम्। इदानीं तत्र अग्रिमं सूत्रं वयं पठामः। तच्च सूत्रम् इत्थं भवति। कुमुदनडवेतसेभ्यो मधुपु इति। तत्र द्वे पदे भवतः। प्रथमं पदं कुमुदनडवेतसेभ्यः इति, द्वितीयं पदं मधुप्। तत्र कुमुदनडवेतसेभ्यः इत्यत्र पञ्चमी विभक्तिः वर्तते। कथं विग्रहः? कुमुदश्च नडश्च वेतसश्च कुमुदनडवेतसाः तेभ्यः कुमुदनडवेतसेभ्यः। एवम् इतरेतरयोगद्वन्द्वः अत्र ज्ञेयः। ततः अनुवर्तनं कस्य कस्य इति चेत् तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। व्याख्याता कथयति कुमुदनडवेतसे एतेभ्यः ड्मतुप् स्यात् इत्यर्थः। कथयति डकारः उपौ, डकारः उपौ च इतः। नाम ड्मतुप् इत्यस्मिन् प्रत्यये यः आरम्भे दृश्यते डकारः सः अपि च उपौ अर्थात् तत्र विद्यमानः उकारः कः? तकारात् परतः विद्यमानः उकारः, पकारश्च अनयोः इतसंज्ञा वर्तते। अयं मत्वर्थ एव इति न पदान्त इति सूत्रभाष्यकैयटयोः स्थितं। नाम अयं चातुरर्थिकः न, अयं मत्वर्थः एव। तत्र भाष्यकारेण कैयटेन च इत्थं, भाष्यकारेण इत्थम् उक्तं वर्तते, कैयटेन तद् व्याख्यातं वर्तते इति। तर्हि एतया पङ्क्त्या ज्ञायते यत् अत्र चातुरर्थिकत्वं नास्ति इति, अथवा चातुरर्थिके अयं प्रत्ययः न कृतः वर्तते इति। परन्तु मूले तु तादृशी चर्चा न कृता। उदग्रन्थः द्रष्टव्यः भवतु नाम इति व्याख्याने अस्माभिः दृश्यते इति तावदेव। अस्तु। किमुदाह्रियते? कुमुद्वान् इति। त्रयः खलु शब्दाः पठिताः सूत्रे, अतः त्रीणि उदाहरणानि सम्भवन्ति। कुमुद्वान्, नड्वान्, वेतस्वान्। तत्र प्रथमं कुमुद्वान् इति उदाहरणं साधनीयम्। तत्र कुमुदाः अस्मिन् सन्ति इति विग्रहः उच्यते। ड्मुत्पि नाम अस्मिन् अर्थे ड्मुतुप् प्रत्ययः, ड्मुतुपि डित्वा टिलोपः। तर्हि कः तत्र विग्रहः कथं? कुमुदा
ड्मतुप्। अतः प्रकृते ड्मतुपि यः डकारः वर्तते तस्य टिसंज्ञत्वात् लोपः भवति, अर्थात् मत् इत्येव खलु अवशिष्यते, स च डित्, अतः डित् डित्वं तस्य वर्तते इति कृत्वा तत्र कुमुदा इत्यत्र विद्यमानः यः आकारः तस्य डित्वात् अर्थात् टेः इत्यनेन सूत्रेण लोपो भवति इति। एवं किल, अतः कुमुद् मत् एतादृशी, नाम ड्मुतुप् इत्यपि तद्धितप्रत्ययः एव खलु, तर्हि अत्र प्रकारान्तरेण यः आ अस्ति तस्य लोपः न सिद्धः। कुतः? कुमुदा इत्यस्य भत्वं नास्ति, अतः टेः लोपः वक्तुम् आपतितः, अतः एव तत्र डित्करणं कृतं। तद्वदेव अस्माकं यः शार्करकम् इत्यत्र यः विचारः आसीत्, तर्हि तत्र शर्करा इत्यस्मात् कक् इति प्रत्ययः यदा विहितः तदा कथं वा तत्र आकारस्य लुक् स्यात् इति। एवं किल। ततः अतः सः विचारः इतोपि अस्माकं संशयकोटौ एव अस्ति। अस्तु, द्रक्ष्यामः कदाचित् अग्रे आगच्छेत् तस्य समाधानं। भवतु नाम। ततः टिलोपः जातः, कुमुद् मत् इति स्थितिः लब्धा। तत्र कुमुद् मत् इति, तर्हि एतावता स्थातव्यम् एकत्र अस्माभिः, कुमुद् मत् इति स्थितिः। इतः अग्रे किं कार्यं भविष्यति इति अग्रे वक्ष्यते। नाम अग्रिमरूपद्वयं यद् वर्तते तयोः द्वयोः रूपयोः अपि मतुप्रत्ययविधानानन्तरं त्रिषु अपि तत्र विशिष्टं कार्यं किञ्चन तद् अग्रे वक्ष्यते। अग्रे कथयति नड्वान् इति। कथं विग्रहः? नडाः अस्मिन् सन्ति इति विग्रहः। एवं किल। तत्र कथयति कुमुद्वान् कुमुदप्राये इत्यमरः इति। कुमुदः नाम तदेव, कुमुदा नाम तत्र श्वेतकमलं कुमुदः इत्यपि स्यात्। अतः कुमुद्वान् कुमुदप्राये इत्यमरः, नाम अमरकोशे अयं शब्दः इत्थम् उदाहृतः। परन्तु नडविषये उक्त्वा वदन्नस्ति व्याख्याता किं कोशपङ्क्तिं, तत्रापि कुमुद्वान् इति प्रयोगसम्बद्धां कोशपङ्क्तिं नडशब्दविषये उक्त्वा कथयन्नस्ति। यत्र कुमुद्वान् इति उक्तवान् तत्रैव कथयेत् खलु, अग्रे आगत्य कुमुद्वान् इति किमर्थं कथयन्नस्ति? कुमुद्वान् इत्यनेन सह एव कुमुद्वान् कुमुदप्राये इत्यमरः तत्रैव खलु वक्तव्यं। नड्वान् इत्यनेन सह पठनस्य किं प्रयोजनम्? अतः एषा पङ्क्तिः अपि पृष्ठे नेतव्या, अर्थात् नड्वान् इति यः विचारः आरब्धः ततः पूर्वं कोशपङ्क्तिः एषा पठनीया। अस्तु, अग्रे किं? वेतस्वान् इति तृतीयम् उदाहरणं खलु। तर्हि अत्र का स्थितिः लब्धः? नड् ड्मतुप्, नड् मत् इति स्थितिः तत्र लभ्यते। कुतः? नडा ड्मतुपः मत् अवशिष्यते। अतः नड इत्यत्र यः अकारः तस्य अकारस्य लोपो भवति। सम्यक्। टेः इत्यनेन अर्थात् टिलोपः भवति, नड् मत्। अतः अत्रापि अयं स्थितिः लब्धा। गत उदाहरणे का स्थितिः लब्धः अस्ति? कुमुद् मत्, तत्रापि दकारः अन्ते अस्ति, मतः पूर्वं यथा टिलोपः जातः। अत्र डकारः अन्ते अस्ति, नड् मत्। तृतीयं रूपमस्ति वेतस्वान्। तत्र वेतसशब्दात् ड्मतुप् प्रत्ययः। तत्र विग्रहः कथं? वेतसाः अस्मिन् सन्ति इति विग्रहः। एवं रीत्या विग्रहः तत्र उच्यते। एवं खलु। तर्हि वेतस इत्यस्मात् शब्दात् तत्र ड्मतुप् प्रत्ययः। वेतस इत्यत्र यः अकारः अस्ति तस्य टेः इत्यनेन लोपः। कुतः? ड्मतुप् प्रत्ययः परतः वर्तते, अतः किम् अवशिष्यते? वेतस् मत्।
तर्हि त्रिषु स्थितित्रयम् अस्माकं पुरतः वर्तते इदानीं। प्रथमस्य उदाहरणस्य कुमुद् मत्, द्वितीयस्य उदाहरणस्य नड् मत्, तृतीयस्य उदाहरणस्य वेतस् मत् इति स्थितिः वर्तते। ततः अग्रिमं कार्यं किं कर्तव्यं? येन कुमुद्वान्, नड्वान्, वेतस्वान् इत्यादीनि उदाहरणानि लभ्येरन्, तदर्थं तत्र आम् कथयति अग्रे। आद्ययोरिति मूले पश्यन्तु। आद्ययोः झयः इति, अन्त्ये मादुपधायाश्च इति वक्ष्यमाणेन वः। कः अर्थः अस्य? आद्ययोः व्याख्यातारं पश्यन्तु। कुमुद्वत् शब्दे, नड्वत् शब्दे च झयः इति मतुपो मस्य वकारः, नाम स्थितिः। कुमुद्वत् इत्यत्र अस्माकं स्थितिः का आसीत्? कुमुद् मत् मकारः एव अस्ति तत्र एतावता मतुपः। नड् मत् मकारः एव अस्ति तत्र एतावता। अतः तस्य यः मकारः, तस्य मकारस्य वकारादेशः केन? झयः इत्यनेन सूत्रेण। तच्च सूत्रमग्रे पठिष्यते। झयन्तात् परतः मतुपः मकारस्य वकारादेशः भवति इति अग्रे पठिष्यते तत् सूत्रम्। परन्तु आवश्यकतानुसारम् अधुना तस्य उल्लेखः कृतः। एवं किल? तर्हि कुमुद्वत् शब्दे, नड्वत् शब्दे च झयः इति मतुपो मस्य वकारः, तस्य तत्र झयः इत्यनेन सूत्रेण मतुपः वकारः। तर्हि किं लब्धं? कुमुद्वत् नड्वत् इति लब्धं। तृतीयः अस्ति, तस्य विषये अन्ते मूले किमुक्तम्? अन्त्ये मादुपधायाश्च इति वक्ष्यमाणेन वः। वेतस्वान्, तत्र व्याख्याता कथयति। वेतस्वत् शब्दे तु तत्र का स्थितिः आसीत्? वेतस् मत्। वेतस्वत् शब्दे तु मादुपधायाश्च मतोर्वोयवादिभ्यः इति अस्ति समग्रमपि तत् सूत्रं। वक्ष्यमाणेन नाम तद् वक्ष्यते अग्रे इति इति मस्य वकारः इत्यर्थः। तत्र विद्यमानस्य मकारस्य वकारः एतेन सूत्रेण भवति। अतः मतुपः मकारस्य वकारादेशविधायकम् इदं सूत्रद्वयम् अस्माभिः तत्र अग्रिमे पाठे नाम अग्रिमेषु प्रकरणेषु पठिष्यते। एवञ्च तत्र नाम तर्हि नड्वत् इत्यस्मात् शब्दात् तत्र प्रथमाविभक्तेः एकवचने विभक्त्यादिकार्यं कृत्वा पुल्लिङ्गे नड्वान् इति रूपं सिद्धं भवति। एवं किल? कुमुद्वत् इत्यस्मात् शब्दात् प्रथमाविभक्तेः एकवचने विभक्तिकार्यं कृत्वा कुमुद्वान् इति रूपं सिद्धं भवति। ततश्च वेतस्वत् इत्यस्मिन् शब्दे तत्र विभक्त्यादिकार्यं कृत्वा वेतस्वान् इति रूपं सिद्धं भवति। तच्च नकारान्तानां रूपसाधनवेलायां अजन्तपुल्लिङ्गप्रकरणे अस्माभिः तद् स्वादिकार्यं विभक्तिकार्यं पठितम् अस्ति। अतः वयं तद् जानीमः। अधुनापि गत उदाहरणे मया किञ्चित् संक्षेपेण तद्विषये उक्तमपि, विभक्तिकार्यविषये। भवतु, रूपाणि सिद्धानि। अत्र केचन सैद्धान्तिकाः विचाराः सन्ति, ये व्याख्यात्रा सन्ति उच्यमानाः। किं कथयति सः इति चेत्, वस्तुतस्तु नड्वत् शब्दे अपि झयः इत्यस्य असिद्धत्वात्, नड्वत् शब्दे झयः इत्यस्य असिद्धत्वात् मादुपधायाश्च इत्येव न्याय्यम् इति। तत्र असिद्धत्वं कुतः इति चेत्, तत्र मादुपधायाश्च मतोर्वोयवादिभ्यः इति सूत्रम् अष्टमाध्यायस्य तृतीयपादस्य नवमं सूत्रं भवति। समीचीनम्। झयः इति सूत्रं तु तत्र दशमं सूत्रं भवति, अग्रिमं सूत्रं भवति। एवं खलु?
तर्हि त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं खलु। तर्हि पूर्वशास्त्रं किम् आदुपधायाश्च मतोर्वोयवादिभ्यः, परशास्त्रं किं झयः इति। अतः प्रकृते असिद्धत्वात्, नाम मकारस्य वकारे कर्तव्ये असिद्धत्वात् झयः इत्यस्य निवृत्तिः स्यात्। अतः मादुपधायाश्च इत्यनेनैव वक्तुं वक्तव्यम् इत्येव न्याय्यम् इति कथयति। तत्र कथयति अग्रे, प्रकरणे प्रकरणम् असिद्धं, नाम प्रकरणे प्रकरणम् असिद्धं भवति, न तु एकस्मिन्नेव प्रकरणे पूर्वयोगं प्रति परस्य असिद्धत्वम् इति। एवं खलु। नाम केचन एवं कथयन्ति, भोः प्रकरणे प्रकरणम् असिद्धं भवति इति, न तु एकस्मिन्नेव प्रकरणे पूर्वयोगं प्रति परस्य असिद्धत्वं भवति इति। नाम एकस्मिन्नेव प्रकरणे एकस्मिन्नेव सन्दर्भे इत्यर्थः। पूर्वयोगं प्रति, पूर्वयोगं नाम पूर्वसूत्रं प्रति परस्य असिद्धत्वं न भवति। यदि एकमेव कार्यं सदृशमेव कार्यं क्वचित् कर्तव्यं वर्तते उभाभ्यां योगाभ्याम् उभाभ्यां सूत्राभ्यां, तर्हि प्रकरणे प्रकरणं तु असिद्धं भवति, परन्तु एकस्मिन् एव प्रकरणे पूर्वयोगं प्रति परस्य योगस्य असिद्धत्वं न भवति इति। प्रकरणे नाम एकस्मिन्नेव प्रसङ्गे इति केचन कथयन्ति। तथा तेषाम् एतत् सिद्धान्तानुसारं झयः मादुपधायाश्च इत्यत्र असिद्धत्वं नास्ति। परन्तु तत्र उच्यते इत्यस्य, नाम एवं रीत्या यः सिद्धान्तः उक्तः वर्तते तस्य सिद्धान्तस्य उपसर्गादसमासेऽपि इति सूत्रभाष्ये दूषितत्वात् सः सिद्धान्तः उपसर्गादसमासेऽपि इत्यत्र सूत्रभाष्ये दूषितः वर्तते, नाम तन्न युज्यते इति। अतः मादुपधायाश्च मतोर्वोयवादिभ्यः इत्यनेनैव उभयत्रापि वक्तुं वक्तव्यं। कथं वक्तव्यं? तेषां कानि कानि निमित्तानि भवन्ति तानि तानि तु सर्वाणि अस्माभिः अग्रे स्फुटीकरिष्यन्ते। तत्तु अग्रे एव ज्ञास्यते। एवं खलु। इति कश्चन विचारः। अत्र तें विचारम् इतोपि स्पष्टतया ज्ञातुं यदिच्छामः तर्हि उपसर्गादसमासेऽपि इत्यत्र विद्यमानं भाष्यम् अस्माभिः सूक्ष्मेक्षिकया भवति द्रष्टव्यं सम्यक्। ततः अग्रे उच्यते वेतस्वान् इत्यत्र रुत्वं तु न। वेतस्वान् शब्दविषये उच्यते। तत्र वेतस् इति सकारः अस्ति खलु, तस्य ससजुषोरुः इत्यनेन रुत्वं भवतु, तत्र उच्यते नैव, अत्र रुत्वं तु न। कुतो न? कथयति अल्लोपस्य स्थानिवत्वात् वेतसा मत् मत् अर्थात् मतुप्, तत्र अकारलोपः केन कृतः? टेः इत्यनेन कृतः। कः तस्य अर्थः? डिति परतः टेर्लोपः भवति इति खलु उच्यते। तर्हि प्रकृते लोपः स्थानिवत् भवति, आदेशः स्थानिवत् स्यात् इति। परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये, एवं खलु। एवं किल, अचः परस्मिन् पूर्वविधौ इत्यनेन इति चिन्तयामि। अस्तु, पश्यामः, पठामः। कथयति अल्लोपस्य स्थानिवत्वात्। लुप्त नाम सकारात् परतः विद्यमानः यः अकारः सः लुप्तः खलु। अतः तस्य स्थानिवत्वात् प्रकृते अन्तेन लभ्यते, नाम पदान्तेन लभ्यते एषः। कः? सकारः, वेतस् इत्यत्र विद्यमानः सकारः पदान्तेन लभ्यते। स्थानिवत्वात् पदान्ते कः आयाति? अकारः आगच्छति। पदत्वं च कथं? स्वादिप्रत्यये परतः। स्वादिप्रत्ययः कः? ड्मुतुप् प्रत्ययः, स्वादिष्व सर्वनामस्थाने इत्यनेन। अतः अकारः यदि स्थानिवत्वेन आश्रितः तर्हि तु सकारस्य रुत्वं न भवति, अतः सः सकारः तथैव तिष्ठति इति। समीचीनं। तत्र उच्यते न पदान्त इति निषेधस्तु न। एवं खलु। नाम पदान्तविधिः एषः, सकारः यः वर्तते।
एवं किल, नाम अकारलोपः यदि स्थानिवद्भावं न प्राप्नुयात् तस्य निषेधः वक्तव्यः। तर्हि निषेधः कुतः? पदान्तविधिः अत्र न प्राप्नुयात्। पदान्तविधिः कः? सकारस्य रुत्वं। तर्हि तत्र उच्यते अचः परस्मिन् पूर्वविधौ इत्यस्य सूत्रस्य तत्र निषेधः यः तत्र उच्यते प्रथमाध्याये प्रथमे पादे अथवा सन्धिप्रकरणे, तत्र नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घचश्चर्विदिषु इति निषेधः तु न प्रवर्तते। कुतः? तत्र व्याख्यानं किञ्चित् कृतमस्ति अस्माभिः। किं? पदे अन्तः इति विगृह्य पदे परतः चर्मावयवे कर्तव्ये, नाम परतः पदमपेक्षितं। पदे परतः नाम परतः पदमपेक्षितं, तदा चर्मावयवे कर्तव्ये, नाम चर्मावयवस्य तत्र कार्ये कर्तव्ये। परपदस्य अजादेशस्य एव किल, नाम परपदस्य यः अजादेशः वर्तते, अचः स्थाने विद्यमानः आदेशः वर्तते, तस्य एव तन्निषेधवृत्तेर्भाष्याभ्युपगमत्वात्। नाम परपदं यदस्ति तस्यैव स्थानिवत् तत्र अजादेशस्य एव तत्र निषेधः न पदान्त इत्यनेन उच्यते, न तु अन्यस्य इति। भाष्ये तथा भाष्यसिद्धान्तं विज्ञाय तथा भाष्ये प्रतिपादितं सिद्धान्तं दृष्ट्वा तथा वयं जानीमः। प्रकृते च वेतिस् मत् अत्र तादृशी स्थितिः नास्ति। अत्र परपदस्थ अजादेशस्य एव तत्र कार्यं न जायमानम् अस्ति, अथवा परपदे अत्र नाम स्थानिवद्भावविचारः नास्ति। अत्र तु पूर्वपदे स्थानिवद्भावविचारः वर्तते। अतः तस्य निषेधस्य कस्य न पदान्त इति सूत्रस्य निषेधस्य प्रवृत्तिः न भवति इति। अतः सः निषेधः तु अत्र न शङ्क्यः। अतः अचः परस्मिन् पूर्वविधौ इत्यनेन एव तत्र स्थानिवद्भावः वक्तव्यः। तेन अकारः अत्र लब्धः भवति। अकारः लब्धः भवति चेत् सकारः पदस्य अन्ते न भवति, अतः तस्य रुत्वम् अपि न भवति इति। सः च अयं विचारः तदेव अस्माभिः सन्धिप्रकरणे स्थानिवद्भावप्रपञ्चनं सर्वमपि यदि सूक्ष्मेक्षैकया ज्ञातं वर्तते, तत्र अयमपि विचारः आसीत्, भवन्तः स्मरेयुः व्याख्यायाम्। अवगतं यदि स्यात् तर्हि अत्र अवगमनाय विलम्बः एव नापेक्षितः। भवतु नाम अग्रे कथयति पूर्वत्रासिद्धेन स्थानिवत् इत्युच्यते। एवं किल, नाम पूर्वत्रासिद्धे सिद्धकाण्डे स्थानिवद्भावो न भवति पूर्वत्रासिद्धे इति किञ्चन वार्तिकम् एतदपि पूर्वं पठितमस्ति अस्माभिः शब्दाधिकारप्रकरणादिषु। इति निषेधोऽपि न, नाम अयं निषेधोऽपि अत्र न भवति इति। एवं किल, यतः वेतस अपि च मत् ण्मतुप् तत्र विहितः कुमुदनडुवेतसेभ्यो ण्मतुप्। तर्हि प्रकृते रुत्वं येन कर्तव्यं तद् खलु त्रिपादिस्थम्। अतः अत्र रुत्वे कर्तव्ये स्थानिवद्भावः न स्यात् इति उच्यते पूर्वत्रासिद्धेन स्थानिवत् इत्यनेन। तर्हि सः निषेधः अपि अत्र न प्रवर्तते। कुतः? तत्र उच्यते पदे अन्तः इति विगृह्य तत्र स्थानिवत्वनिषेधव्यावृत्तिसाधनपरभाष्यप्रामाण्येन पदे अन्तः इति विग्रहः क्रियते। पदे अन्तः इति कस्य विग्रहः क्रियते? पूर्वत्रासिद्धेन स्थानिवत् इत्यत्र तु पदान्तविचारः न आगतः, अयं तु न पदान्त इत्यत्र विचारः खलु आगतः। अस्तु पश्यामः।
तत्र स्थानिवत्वनिषेधव्यावृत्तिसाधनपरभाष्यप्रामाण्येन अस्तु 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 तत्रत्यः कश्चन प्रसङ्गः एषः अत्र पदयन्तः इति सम्बन्धः नापि स्यात् इति विगृह्य नाम एवं विग्रहं कृत्वा तत्र स्थानिवत्वनिषेधव्यावृत्तिसाधनपरभाष्यप्रामाण्येन नाम स्थानिवत्वनिषेधस्य व्यावृत्तिः भवतु एतादृशी तत्र सिद्धिः अथवा साधनम् एतादृशं यत् कृतं वर्तते तत्परभाष्यप्रामाण्येन किम् उच्यते मुख्यविषयः तु अधुना उच्यते अग्रे किं पदचर्मावयवकार्यविधायकातिरिक्तस्य एव त्रैपादिकस्य ग्रहणात् इति एवं खलु नाम तत्र एवं सिद्धान्तः ज्ञायते यत् येन त्रैपादिकेन पदस्य चर्मावयवस्य कार्यं क्रियमाणं वर्तते तदतिरिक्तस्य एव तत्र ग्रहणं कर्तव्यं क्व पूर्वत्रासिद्धेन स्थानिवत् प्रकृते तु अल्लोपे सति पदस्य चर्मावयवत्वेन कः लभ्यते वेतस् इत्यस्य सकारः अतः तत्र अयं निषेधः न प्रवर्तते कः पूर्वत्रासिद्धेन स्थानिवत् अर्थात् तत्र स्थानिवद्भावः भवत्येव अकारः लभ्यते एव त्रैपादिकस्य ग्रहणादिति शब्देन्दुशेखरे विस्तरः नाम अयं विचारः शब्देन्दुशेखरग्रन्थे नागेशभट्टेन विस्तरेण प्रतिपादितः वर्तते अधिकविस्तारार्थं तु अस्माभिः तत्रैव द्रष्टव्यम् इत्युच्यते एवं किल इति केचन अतिरिक्ताः यद्यपि मूले एते विचाराः न चर्चिताः परन्तु व्याख्यात्रा केचन एते विचाराः अत्र कृताः अस्माभिः श्रुताः अतः यथामति तेषाम् अवगमनाय इह प्रयत्नः कर्तव्यः समीचीनं भवतु अग्रे कथयति व्याख्याता महिषाच्चेत्यनन्तरं तु ड्मतुबिति शेषः इति नाम महिष इति शब्दात् परं तु ड्मतुप् इति प्रत्ययः भवति तदर्थं तत्र वार्तिकम् उच्यते नाम वार्तिकं यदा आरब्धं वस्तुतः एतदपि अस्तु सम्यक् नाम वार्तिकस्यैव आरम्भं कृतवान् ग्रन्थकारः परन्तु स्थूलाक्षरैः आदौ लेखनीयं महिषाच्चेति यथा अस्य शैली अस्ति एव अस्तु न लिखितवान् यदि तर्हि अस्माभिः अवगन्तव्यं तावदेव वार्तिकमस्ति मूले पश्यन्तु किमस्ति महिषाच्चेति वक्तव्यम् इति तर्हि तत्र प्रथमं पदं भवति महिषात् पञ्चमी विभक्तेः एकवचनम् अस्ति च इति अव्ययपदम् अस्ति इति इत्यपि अव्ययपदम् अस्ति वक्तव्यम् इति प्रथमान्तं नाम महिषात् तत्र व्याख्याता कथयति महिषात् इति वार्तिके यत् पठितं तस्मादनन्तरं ड्मतुप् भवति इति शेषः नाम एवं रीत्या वार्तिकस्य अर्थः पूरणीयः इत्यर्थः किं साधनीयं महिष्मान् नाम देशः इति अयं देशः महिष्मान् वर्तते इति एवं किल अतः तत्र व्याख्याता कथयति महिषाः अस्मिन् सन्ति इति विग्रहः चातुरर्थिके अत्र प्रत्ययः क्रियते मतुप् वार्तिकेन का स्थितिः जाता महिष मतुप् न ड्मतुप् क्रियते का स्थितिः जाता महिष मतः डित्वात् टेः इत्यनेन महिष इत्यत्र विद्यमानस्य अकारस्य लोपः महिष मत् तत्र कथयति अल्लोपस्य स्थानिवत्वान् जस्त्वं प्रकृतेपि अल्लोपः स्थानिवद्भावेन अत्र प्राप्तः भवति यथा पूर्वम् उक्तम् अतः जस्त्वन्न भवति महिष इत्यत्र विद्यमानः यः षकारः तस्य जस्त्वन्न भवति समीचीनम् तर्हि अन्यथा षकारस्य डकारः इति भवति स्म जलाञ्जषोन्ते इत्यनेन इत्यर्थः एवं तर्हि अस्माकं सविधे किं लब्धं महिष मत् इति स्थितिः लब्धा
महिष्मत् इति रूपं सिद्धं, महिष्मत् इति शब्दः सिद्धः, पुल्लिङ्गे महिष्मान् इति भवति विभक्त्यादिकार्यं कृत्वा। तत्र व्याख्याता कथयति, किं कथयति पश्यन्तु। प्रत्यये भाषायां नित्यम् इति तु न, तत्र वार्तिकं पठितं खलु अस्माभिः, चिन्मयं चिन्मात्रम् इत्यादीनि रूपाणि सन्धिप्रकरणे साधितानि किल। तेन प्रकृते नाम किमुच्यते इति तु नाम तस्य प्रकृते प्रवृत्तिः नास्ति। यर् प्रत्याहारेऽन्तर् भवति खलु अयं षकारः, अतः यरोनुनासिकेनुनासिको वा इत्यनेन यदनुनासिकत्वम् उच्यते तत् प्रत्ययभाषायां नित्यं स्यात् इति। तस्य अत्र प्रवृत्तिः नास्ति। कुतः? तस्य सवर्णे परतः विधेः, तदर्थं तस्य वर्णस्य कश्चन सवर्णवर्णः अपेक्षितः भवति, एवं खलु। तत्र न हि षकारस्य सवर्णोऽनुनासिकः अस्ति, षकारस्य यः कोऽपि वर्णः तादृशः सवर्णी नास्ति यः अनुनासिकः स्यात्, यः अस्य षकारस्य स्थाने आगन्तुं शक्नुयात्, एवं खलु। तथैव किल महिष मत् इत्यवस्थायाम् यद्यपि ऋटुरषाणां मूर्धा इत्युच्यते, परन्तु तत्र स्थानसाम्यमेव पर्याप्तं नास्ति, प्रयत्नसाम्यमपि तत्र अपेक्षितम्। अतः एव चतुर्मुख इत्यादौ अपि रेफस्य अनुनासिकत्वेन णकारः न भवति, चतुर्मुखः इति अनिष्टः प्रयोगः अन्यथा स्यात्। तद्वत् प्रकृतेपि तादृशी एव अनिष्टता स्यात्। स चायं विचारः मूले एव तत्र यरोनुनासिकेनुनासिको वा इत्यत्र विचार्यते इति भवन्तः जानन्ति। न जानन्ति चेत् तत्र पुनः एकवारं पठित्वा स्मर्तव्यं, तदा एषा पङ्क्तिः स्वतः एव अवगता भवति इति। समीचीनं भवतु इति एतावान् विशेषः एतद्वार्तिकगतः, अपि च कुमुदनडवेतसेभ्यो णुतुप् इति सूत्रगतश्च। सम्यक्। ततः अग्रिमम् इदानीं सूत्रं वयं द्रक्ष्यामः। अग्रिमं सूत्रम् इत्थं भवति, नडशादाड्वलच् इति पदविभागः द्रष्टव्यः, पदच्छेदः। प्रथमं पदं भवति तत्र नडशादात् इति, द्वितीयञ्च पदं भवति ड्वलच् इति। नडशादात् इति पञ्चमी विभक्तेः एकवचनं भवति। ड्वलच् इति विधीयमानं प्रथमान्तं भवति, तस्य वल इति अवशिष्यते। डचावितौ इति कदाचित् वदेत्, व्याख्याता वक्ष्यति। अस्तु, भवतु नाम। विग्रहः नडश्च शादश्च नडशादं समाहारद्वन्द्वः वर्तते, तस्मात् नडशादात् इति, एवं किल। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि लभ्यते, तस्य अनुवर्तनं भवति इत्यर्थः। समीचीनं। तत्र किं कथयति व्याख्याता तं पश्यामः। डित्वा टिरोपः इति मूले सूत्रार्थः उक्तो वा नोक्तः, सामान्यः नाम विशेषो नास्ति, अतः नोक्तः। कः सूत्रार्थः तर्हि इति चेत् नड शाद इति एताभ्यां शब्दाभ्यां चातुरर्थिकः ड्वर्च् प्रत्ययः भवति, तावदेव। किं कथयति, डित्वा टिलोपः नाम ड्वलचपि डित्, तस्मिन् च ड्वलच् डचौ इति डकारस्य इति संज्ञा भवति चुटु, चकारस्य च इति संज्ञा भवति हलन्त्यम् इत्यनेन। सम्यक्। अतः तत्र डित्वा टिलोपः ज्ञेयः। भवतु नाम। उदाहरणे तस्य प्रयोजनं भविष्यति डित्वा टिलोपस्य। किम् उदाह्रियते?
व्याख्यात्रा तु द्वितीयमेव उदाहरणम् उच्यमानमस्ति। प्रथमस्य विषये चर्चां न कृतवान्। प्रथमं वयं द्रक्ष्यामः। नड्वलः इत्युच्यते। कथं विग्रहः इति चेत् नडाः सन्ति अस्मिन् देशे इत्येवं विग्रहः। नडशादात् ड्वलच् इत्यनेन सूत्रेण नड इत्यस्मात् ड्वलच् प्रत्ययः। नडः क्षुपविशेषः। हिन्दीभाषायां सरकण्डा इति कथयन्ति। भाषान्तरे न ज्ञायते। विशेष अर्थज्ञानाय कोशः द्रष्टव्यः भवतु नाम। तर्हि नडाः सन्ति अस्मिन् देशे, सः सोऽयं देशः नड्वलः। तर्हि नडशब्दात् ड्वलच् प्रत्ययः, तस्य वल अवशिष्यते, टेः लोपः, अर्थात् नड इत्यत्र डकारोत्तरवर्ती यः अकारः तस्य लोपः, नड्वल सुप्रत्ययः सस्य रुत्वे विसर्गः सति नड्वलः इति रूपं सिद्धं भवति। तत्र कोशस्य पङ्क्तिं ददाति। शाद्, परन्तु शादशब्दविषये ददाति। नड्वल् इति शब्दविषये नोक्तवान्। किं कथयति, मूले कोशपङ्क्तिं पश्यन्तु। शादो जम्बालघासयोः इत्यमरः इति। शादशब्दः तत्र जम्बालः प्रायः पङ्कः इत्यर्थः। घासः नाम घासः। हिन्दीभाषायामपि घास् इत्युच्यते। घासः नाम तद् तृणविशेषः इति। अस्तु, तत्र अतः शादो जम्बालघास नाम जम्बालार्थे घासार्थे च शादशब्दः प्रयुज्यते इति अमरकोशे उक्तमस्ति इति मूले ग्रन्थकारः कथयन् अस्ति। ततः शाद्वल इति नाम उदाह्रियते किल। तर्हि किं तत्र शादवलच्, शादवल डित्वात् ड्वलच्, वलच् क्षन्तव्यः, वलच् इति न ड्वलच्। तर्हि शादवल, तर्हि तत्र दकारोत्तरवर्ती यः अकारः तस्य अकारस्य लोपः। शाद्वल सुप्रत्ययः सस्य रुत्वे विसर्गे सति शाद्वलः इति रूपं सिद्धं भवति इति। एवं खलु। तत्रैव व्याख्यात्रा तत्रैव उक्तं। किमुक्तं? शादा अस्मिन् सन्ति इति विग्रहः। शादः दन्त्योपधः नाम दकारः यस्य उपधायां। डोपदः इत्यन्ये केचन डोपदं नाम नडषाडाड्वलच इत्यपि वदन्ति। नाम षाड इत्यपि केचन एतत् पठन्ति इति। तत्र कथयति नडप्राये नड्वान् नड्वल इत्यपि अमरः, शाद्वलः शादरहिते इति च कोशवाक्यानि प्रदाय अस्य अर्थविशेषं कथयन् अस्ति। विस्ताराय इमाः पङ्क्तयः कोशस्य कोशे यदि अवलोक्यन्ते तर्हि इतोपि अनयोः शब्दयोः अर्थस्य स्पष्टता भवति इत्यर्थः। सम्यक्। ततश्च इदं सिद्धं नाम नडशादाड्वलच इत्यस्मिन् इति सूत्रस्थः विचारः सम्पन्नः। तत्रत्यानि उदाहरणानि अपि दृष्टानि। समीचीनम्। अग्रिमं सूत्रं भवति शिखाया वलच् इति। शिखायाः इति षष्ठ्यन्तं, वलच् इति प्रथमान्तं, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अनुवर्तते। तत्र मूले तु साक्षात् उदाहरणं दत्तं। व्याख्याता किं कथयन् अस्ति तत् पश्यामः। निवृत्ताद्यर्थं सूत्रं देशे तन्नाम्नि निवृत्ताद्यर्थं सूत्रं देशे तन्नाम्नि बाधनार्थम् इति। नाम निवृत्ताद्यर्थम् इदं सूत्रं वर्तते। नाम तेन निर्वृत्तं, तस्य निवासः दूरभावश्च। देशे तन्नाम्नि नाम इत्यस्मिन् अर्थे यः अणप्राप्तः औत्सर्गिकः तस्य बाधनार्थम् इदं सूत्रं वर्तते। देशे नाम तदस्मिन् अस्ति इति देशे तन्नाम्नि इत्यस्मिन् अर्थे न भवितुमर्हति वा? अथवा देशे तन्नाम्नि निवृत्ताद्यर्थम् इत्यत्रापि सम्बध्यते एव खलु। तत्सर्वम् अस्माभिः पूर्वं दृष्टम्। अतः एवमपि वक्तुं शक्यते अन्वयसौकर्येण। देशे तन्नाम्नि अर्थे गम्यमाने निर्वृत्ताद्यर्थम् इदं सूत्रम् अणः बाधनार्थं वर्तते। नाम औत्सर्गिकः अण प्राप्नोति, तस्य बाधः अत्र क्रियते। तत्तु पूर्वमपि यथावत् एवमेव भवति इति
सम्यक्। तर्हि किं रूपं किं? शिखावलम् इति। कथं विग्रहः? शिखाः सन्ति अस्मिन् देशे इति शिखावलः देशः। शिखाशब्दात् वलच् प्रत्ययः। शिखावल, शिखावल सुप्रत्ययः सस्य ऋत्वे विसर्यते। तर्हि पश्यन्तु, अत्रापि वलचि सति निमित्ताभावे शिखा इत्यस्य ह्रस्वः न जातः। अवधानं कुर्वन्तु। पुनः अहं पूर्वम् अस्माभिः यद् उदाहरणं तत्र शार्करकम् इति साधितं, तर्हि तत्रापि शर्करा इत्यस्मात् ककि परतः आकारस्य लोपः न स्यात् इति भाति मम पुनः पुनः। अस्तु, भवतु। सर्वं विचार्य एव, सर्वं दृष्ट्वा एव, शास्त्रीयां व्यवस्थां समग्रामपि दृष्ट्वैव वयं निर्णयं करिष्यामः। तत् साधु वा असाधु वा अथवा अस्माकमेव तत्र ज्ञानाभावः। अस्तु, ततः अग्रे कथ्यते दन्तशिखात् संज्ञायाम् इति पञ्चमे वक्ष्यमाणं तु अदेशेऽपि शिखावल इति रूपार्थं। तत्र अग्रे पञ्चमाध्याये वक्ष्यते एकं सूत्रं, किं? दन्तशिखात् संज्ञायाम् इति पञ्चमे, नाम पञ्चमाध्याये यद् वक्ष्यते तत्तु अदेशेऽपि शिखावलः, नाम अदेशार्थे अपि शिखावलः इति रूपं लभ्येत। तदर्थं तत्सूत्रम् अग्रे वक्ष्यते। तत्रापि वलचः प्रसङ्गः कश्चन वक्ष्यते, तत्र अर्थः भिन्नः इति। एतावान् विशेषः अस्मिन् सूत्रे भवति। एवञ्च अस्य पाठस्य अत्रैव उपसंहरणं कुर्मः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु चातुरर्थिकप्रकरणस्यास्य अयम् अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।